माधव महोदयः शृणोति? प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृत तस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षं ननु कुर्याम विश्वं शांति समन्वितम्। ओम शांति शांति शांति। धन्यवाद। गतदिवसे वयम् इदानीम् अस्माकं प्रकरणं चलति तत्पुरुषसमासः। तत्पुरुषसमासे वयम् इदानीं पर्यन्तं तत्पुरुषस्य भेदान् दृष्टवन्तः। तदनन्तरं कर्मधारयसमासः दृष्टः। कर्मधारयसमासे विशेषणपूर्वपदः, तदनन्तरं विशेषण उत्तरपदः, विशेषण उभयपदः, उपमानपूर्वपदः, उपमान उत्तरपदः, अवधारणापूर्वपदः, संभावनापूर्वपदः, मध्यमपदलोपः, मयूरव्यंसकाति। एतावत्पर्यन्तं तत्र वयं दृष्टवन्तः कर्मधारयसमासे गतदिवसे। तदनन्तरं दिगुसमासः अपि आरब्धवन्तः। दिगुसमासे तु तद्धितार्थद्विगुः, उत्तरपदद्विगुः, अनन्तरं समाहारद्विगुः, नञ् प्रभृतयः, कुसमासः, गतिसमासः। एतावत्पर्यन्तं वयं पठितवन्तः। गतिसमासः इति अस्माकं विषयः आसीत्। तद् अहमत्र स्क्रीन् शेर् करिष्यामि, भवन्तः द्रष्टुं शक्नुवन्ति। एतावत्पर्यन्तं वयं दृष्टवन्तः। जीविकामिव कृत्वा जीविका कृत्य जीविकाम् इव अवश्यं कृत्वा इत्यर्थः। उपनिषदमिव कृत्वा इति उपनिषत् कृत्य उपनिषदमिव रहसि ग्राह्यत्वेन कृत्वा इति तस्य अर्थः। एतावत्पर्यन्तं वयम् अस्माकम् अन्तिमः वर्गः एतावत्पर्यन्तम् आसीत्। ततः अग्रे इदानीम् अस्माभिः गन्तव्यम् अस्ति। तत्र वयं पश्यामः। इदानीम् अत्र अग्रिमः विषयः अस्ति प्रादिसमासः इति अस्ति। प्रादिसमासः तत्र प्रादयः इति 22 निपाताः सन्ति। प्र, परा, अप, सम इत्यादयः। तदुपयुज्य अथवा तेषां निपातानां प्रयोगः योगः यत्र भवति तादृशः समासः प्रादिसमासः इत्युच्यते। कुगतिप्रादयः इति पाणिनीयं सूत्रं तस्य प्रमाणं। कुगतिप्रादयः इति अस्ति तत्र। एकक्षणं तद् वयम् एकक्षणं पश्यामः। तत्र भवन्तः तद् अष्टाध्यायी.com मध्ये अपि द्रष्टुं शक्नुवन्ति। अत्र अस्ति कुगतिप्रादयः इति सूत्रं दर्शयामि। तद् महत्त्वपूर्णं सूत्रमस्ति। तेन बहुविधसमासाः तत्र भवन्ति। कुगतिप्रादयः इति अस्ति। एकक्षणं
एतद् किञ्चित् महत्त्वपूर्णं सूत्रमस्ति इति अहं तत्र दर्शयामि। एतदेव अस्ति कुगतिप्रादयः इति एतत् सूत्रमस्ति। पश्यतु अत्र एतदेव अस्ति, तस्य विवरणमस्ति। कुगतिप्र आदयः इति सूत्रार्थः तत्र एवमस्ति। सिद्धान्तकौमुदी एते समर्थेन नित्यं समस्यन्ते इति अस्ति। नित्यमिति कुशब्द एतस्य विवरणमस्ति, भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। कु इति अस्ति, प्रा इति अस्ति, कुसमासः, अनन्तरं गतिसमासः, अनन्तरं प्रातिसमासः इति त्रयम् एतेन सूत्रेण भवति। तत्र कुसमासः इति वयं परह्यः यदा अस्माकं गतवर्गे वयं दृष्टवन्तः। गतिसमासस्यापि गतदिवसे वयं दृष्टवन्तः। तत्र एकः अपरः विषयः अस्ति, यत् प्रादयः इति, तदत्र प्रतिपादितम्। एतदस्ति तस्य सूत्रम् इति केवलं भवताम् अवधानाय। अग्रे गच्छामः। प्रातिसमासस्य उदाहरणानि पश्यामः। तत्र एवमस्ति, पश्यतु। प्रादयः शब्दान्तरेण नित्यं समस्यन्ते। प्रादयः इत्युक्ते के? प्र, पर, अप, सम इति 22 तत्र इत्यादयः 22 सिद्धान्तकौमुद्याम् अस्ति तत्। नित्यसमासत्वाद् अस्वपदविग्रहः। अत्रापि एवमस्ति। एषः समासः नित्यसमासः अस्ति। नित्यसमासः भवति चेत् वयं जानीमः, नित्यसमासस्य लक्षणं नाम नित्यसमासे तु स्वपदविग्रहः न भवति, अस्वपदविग्रहः भवति इत्यर्थः। अस्वपदविग्रहः भवति इत्युक्ते तत्र समासे ये शब्दाः भवन्ति तान् विहाय अन्ये शब्दाः विग्रहे भवन्ति इत्यर्थः। तदेव नित्य अस्वपदविग्रहः इति। सामान्यतः यदा वयम् आरम्भे तद् दृष्टवन्तः, समासः द्विधा भवन्ति। केचन नित्यसमासाः भवन्ति, केचन अनित्यसमासाः भवन्ति, वैकल्पिकाः। यत्र वैकल्पिकाः भवन्ति, यदा राज्ञः पुरुषः, राजपुरुषः इत्यादि, तत्र तु नित्यसमासः नास्ति, सः स्वपदविग्रहः भवति। यः नित्यसमासः भवति सः अस्वपदविग्रहः भवति इति अस्माभिः ज्ञातव्यम् इत्यर्थः। तदनन्तरं पुनः यदा तस्य उदाहरणानि, प्रातिसमासस्य कानिचन उदाहरणानि तत्र पश्यतु। शोभनः पुरुषः इति अस्ति। शोभनः पुरुषः, सुपुरुषः इति अस्ति। तत्र पश्यतु, विग्रहवाक्ये शोभनः पुरुषः इति विग्रहवाक्यमस्ति। परन्तु यदा समासः भवति चेत् तत्र सुपुरुषः इति भवति। अर्थात् सुपुरुषः इति समस्तशब्दे ये शब्दाः भवन्ति, पदानि सन्ति, यानि पदानि सन्ति, तानि पदानि अत्र न। शोभनः पुरुषः इत्यत्र भिन्नशब्दाः पदानि भवन्ति। एतदेव अस्वपदविग्रहः इति। शोभनः जनः सुजनः इति अस्ति। शोभनः जनः सुजनः इति। तदनन्तरं दुराचारः पुरुषः दुष्पुरुषः इति अस्ति। दुराचारः पुरुषः दुष्पुरुषः इति तत्र एकम् उदाहरणं। तदनन्तरम् अतिक्रान्तः मालाम् इति अतिमालः। अतिक्रान्तः मालाम् इति अतिमालः इति तत्र एकः शब्दः। एते केचन शब्दाः एवं तत्र दत्ताः सन्ति। तत्र वयम् अग्रे गच्छामः। यदा अभिगतः मुखम् इति अभिमुखम् इति अस्ति। अभिगतः इति एकपदमस्ति। तद् अभिगतः मुखं कदाचित् भवतां तत्र यत् पुस्तकमस्ति तत्र किञ्चित् मुद्रणे किञ्चित् भेदः अस्ति। तत्र अनन्त अभि इति अनन्तरं पुनः एक समचिह्नं दत्तमस्ति। परन्तु अभिगतः मुखम् अभिमुखः इति तत्र विग्रहवाक्यं। प्रतिगतः अक्षम्, अक्षमिति इन्द्रियम् इत्यर्थः। पश्यतु, प्रगतः अत्र तत्र भाषाशब्दः तदुदाहरणं तत्र नास्ति, एतदस्ति। प्रतिगतः अक्षम् इन्द्रियम् इत्यर्थे प्रत्यक्षः इति शब्दः। प्रगतः आचार्यः, प्रगतः आचार्यः प्राचार्यः इति अस्ति। तदनन्तरं
अतिक्रांता श्वानम् इति अतिश्वी इति अस्ति। अतिश्वी इति अतेः शुनः इति अस्ति, तत्र सूत्रमस्ति अति इति अव्ययः, तस्मात् परः यः श्वन् शब्दः तदन्ताद् तत्पुरुषाद् टच् स्यात् इति अतिश्वी इति स्त्रीलिङ्गे तत्र अतिश्वी इति तत्र अस्ति। अतिक्रान्ता श्वानम् इति अतिश्वी इति अस्ति। तदनन्तरम् अवकृष्टः कोकिलया इति अवकोकिलः इति कोकिलया आहूतः इत्यर्थः। अवकृष्टः कोकिलया इति अवकोकिलः कोकिलया आहूतः इति तस्य अर्थः। एतेषां नियमाः सन्ति, भवन्तः जानन्ति, तत्र भवतां यदि यदि ये पठन्ति तत्र भवताम् अस्ति एतस्य टेक्स्ट् अस्ति समासः इति। तत्र द्वित्राणि वार्तिकानि भवन्ति, तत्र तस्य प्रमाणं तदस्ति। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति एकं वार्तिकमस्ति। अवादयः कृष्टाद्यर्थे तृतीयया इति एकं वार्तिकमस्ति। पर्यादयः ग्लानाद्यर्थे चतुर्थ्या इति एकं वार्तिकमस्ति। निरादयः क्रान्ताद्यर्थे पञ्चम्या इति एकं वार्तिकमस्ति। एवं चत्वारि वार्तिकानि तत्र सन्ति। तदेव एतेषां समासानां प्रमाणं। यदा यदा उदाहरणं तत्र अतिक्रान्ता श्वानम् इति अत्यादयः क्रान्ताद्यर्थे द्वितीयया, तत्र अति इति अस्ति, अनन्तरं क्रान्तादि अर्थे द्वितीयान्तशब्देन सह समस्यते इति अस्ति। तर्हि अतिक्रान्ता श्वानम् इति तत्र भवति। अवकृष्टकोकिलया तृतीयान्तशब्देन सह समासः कृष्टादि। पर्यादयः ग्लानाद्यर्थे पश्यतु, परिग्लानः अध्ययनाय, पर्यध्ययनः पठितुम् असमर्थः जातः, ग्लानिः अभूत् इत्यर्थः। परिग्लानः अध्ययनाय पर्यध्ययनः परिग्लानः इत्यर्थः। तदनन्तरं पश्यतु, उत्क्रान्तः कुलात् इति उत्कुलः, उत्क्रान्तः कुलादिति उत्कुलः इति शब्दः। एतावन्ति उदाहरणानि तत्र दत्तानि सन्ति। निरक्रान्तः कौशाम्ब्याः इति निष्कौशाम्बिः इति उदाहरणमस्ति। निरक्रान्तः कौशाम्ब्याः इति समासः भवति चेत् निष्कौशाम्बिः इति रूपं भवति। तर्हि एवं कानिचन उदाहरणानि तत्र प्रातिसमासस्य दत्तानि सन्ति। प्रातिसमासः इति महान् दीर्घः समासः, बहूनि उदाहरणानि सन्ति। तत्र किञ्चित् कानिचन उदाहरणानि परिचयाय अत्र दत्तानि सन्ति। वयं पूर्णपठनानन्तरं किञ्चित् अग्रे पुनः इतोपि उदाहरणानि वयं द्रष्टुं शक्नुमः, परन्तु इदानीम् एतावदेव उदाहरणानि एतानि दत्तानि सन्ति। तर्हि एतद् इदानीं यत् प्रतिपादितं तत् प्रातिसमासस्य उदाहरणानि सन्ति। एतानि प्रातिसमासस्य उदाहरणानि। वयम् अग्रे गच्छामः। तत्र अग्रे पश्यामः। एकक्षणं पश्यतु, उपपदसमासः इति अग्रिमः विषयः। उपपदसमासः इति अग्रिमः एकः विषयः। तत्र एकक्षणं उपपदं सुबन्धम् एतदपि बहु प्रसिद्धमस्ति। तत्र उपपदमतिम् इति सूत्रमस्ति तस्य। उपपदं सुबन्धं शब्दान्तरेण नित्यं समस्यते इति अस्ति। उपपदं नाम काचन संज्ञा इति अस्ति। उपपदसमासे सर्वमपि पूर्वपदम् उपपदसंज्ञायुक्तं भवति। नित्यसमासत्वाद् अस्वपदविग्रहः एतावदस्ति। तत्र एवमस्ति, पश्यतु, उपपदं सुबन्धम् अर्थात् एकस्य शब्दस्य समीपं यत् अन्यत् पदम् आयाति तद् उपपदम् इत्युच्यते। उपपदं सुबन्धं शब्दान्तरेण नित्यं समस्यते। तत्र उपपदं नाम किमस्ति? उपपदं नाम काचित् संज्ञा अस्ति, यत् नाम अस्ति। तत्र उपपदसमासे
सर्वमपि पूर्वपदम् उपपदसंज्ञा युक्तं भवति। उपपदमिति पाणिनिना दत्तमस्ति। उपपदमतिम् इति सूत्रेण तत्र उपपदम् इति संज्ञा अस्ति। उपपदमतिम् इति दर्शयामि। तदेकं सूत्रमस्ति। दर्शयामि। इदं सूत्रमस्ति। उपपदसंज्ञाविधायकं सूत्रं, समासविधायकं सूत्रम्। उपपदम् इति तत्र नित्यं सः इति सर्वमस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। नित्यमिति वर्तते। उपपदम् अतिङन्तं समर्थेन शब्दान्तरेण सह समस्यते नित्यम् इति अस्ति। तत्र समासविधायकं सूत्रम् एतदस्ति। उपपदम् अतिङन्तं समर्थेन शब्दान्तरेण सह समस्यते नित्यं तत्पुरुषस्य समासः भवति इति उक्तं। तत्र एतत् सूत्रम् एतस्य कृते महत्त्वपूर्णमस्ति। एतद् भवता एकवारं स्मर्तव्यमस्ति इत्यर्थः। तावदेव तत्र वक्तव्यमस्ति। उदाहरणानि पश्यामः। तत्र पश्यतु, कानिचन उदाहरणानि तत्र दत्तानि सन्ति। कुम्भं करोति इति कुम्भकारः। पश्यतु, तत्र कुम्भम् इति तत्र उपपदमस्ति। कुम्भं करोति, करोति इति कारः, करोति इति कारः। कुम्भं प्लस् कारः कुम्भकारः इति तत्र समासः भवति। उपपदसमासः इत्युच्यते। तत् पश्यतु, निशां करोति इति निशाकरः चन्द्रः। निशां करोति इति निशाकरः। एवम् अन्यानि उदाहरणानि द्रष्टव्यानि भवन्ति। एतानि सर्वाणि उदाहरणानि उपपदसमासस्य उदाहरणानि भवन्ति। निशां करोति इति निशाकरः। उष्णं भुङ्क्ते इति उष्णभोजी इति अपरम् उदाहरणं। सोमेन इष्टवान्, सोमयागं कृतवान् इत्यर्थः। सोमेन इष्टवान् इति सोमयाजी इति उदाहरणम्। अपरं पश्यतु, शास्त्रं करोति इति शास्त्रकृतः इत्यपि एकः शब्दः अस्ति। अब शास्त्रकृत् इति, क्षम्यतां, तत्र मुद्रणे कश्चन दोषः जातः। शास्त्रं करोति इति तत्र किं भवति? शास्त्रकृत् इति अस्ति। शास्त्रकृत् इति अस्ति। अनन्तरम् अथवा शास्त्रकारः। एवमेवम् अत्रापि भाष्यं करोति इति भाष्यकृत् इति अस्ति। भाष्यकृत् इति अस्ति। अन्यथा किं वदति? अन्यथा भाष्यकारः इति अस्ति। भाष्यकारः इति भवति तत्र। इति उदाहरणद्वयमस्ति। शास्त्रं करोति इति शास्त्रकृत् शास्त्रकारः, अनन्तरं भाष्यं करोति इति भाष्यकृत् भाष्यकारः इति अस्ति। अन्यानि अपि कानिचन उदाहरणानि सन्ति। पश्यतु, प्रियं वदति, प्रियं वदति इति प्रियं वदः, प्रियं वदति इति प्रियं वदः, प्रियं वदा इति प्रसिद्धः शब्दः अस्ति। अनन्तरं पुनः भयं करोति इति भयङ्करः। तत्र एतत् सर्वं तत्र नियमः अस्ति, सूत्रमस्ति एतस्य सर्वस्य। प्रियं करोति, प्रियं वदति इति प्रियं वदः, भयं करोति इति भयङ्करः, वशं वदति इति वशं वदः, अनन्तरम् अभयं करोति इति अस्ति, अभयं करोति इति अभयङ्करः, अभयङ्करः इति अस्ति। अर्थात् सः अभयं ददाति, यस्य कस्यापि कृते अभयं करोति इति अभयङ्करः। वशं वदति इति वशं वदः तदभवत्, अभयं करोति अभवत्। पण्डितम् आत्मानं मन्यते इति पण्डितं मन्यः, तत्र एवं तादृशः कश्चन प्रयोगः अस्ति। अथवा पण्डितमानी इति किञ्चित् निन्दार्थकः शब्दः। आत्मानं पण्डितं मन्यते इति अस्ति। आत्मानं पण्डितं मन्यते इत्यर्थे तत्र किं भवति? पण्डितं मन्यः इति एकः शब्दः, अथवा पण्डितमानी इति शब्दः भवति। पण्डितमानी
इति अस्ति तर्हि शब्दद्वयं तत्र अस्ति एवमेवं शय्यायाः उत्थायं शय्योत्थायम् इति प्रयोगः शय्यायाः उत्थायं एकः प्रयोगः तत्र किम् अस्ति तस्य आशयः एवमस्ति तद् किञ्चित् एक फ्रेज़् इव अस्ति कथं शय्योत्थायं धावति इति एकः प्रयोगः तत्र दत्तः अस्ति शय्योत्थायं धावति इत्युक्ते कश्चन प्राचीनः प्रयोगः तत्र एवमस्ति एवं नाम त्वरते यद् अवश्यं कर्तव्यमपि नापेक्षते शय्योत्थानमात्रम् अपेक्षते अस्य वाक्यस्य अर्थः एवमस्ति केचन एवं भवन्ति खलु यदा उत्थाय झटिति स्वस्वकर्मणि व्यापृताः भवन्ति तत् सूचयति तत्र शय्योत्थायम् इति अन्यत् किमपि नापेक्षते यदा आलस्यं वा तादृशं किमपि न भवति केवलम् उत्तिष्ठति कार्यं आरब्धं करोति इति अन्यत् किमपि यदा यदा कोऽपि प्रातःकाले उत्तिष्ठति तदा किञ्चित् यदा कार्यम् आरब्धं कर्तुं किञ्चित् चायपानादिकं वा भवतु एतत् सर्वं भवतु किञ्चित् आलस्यमिति तत् किमपि नास्ति केवलम् उत्थानम् अपेक्षते त्वरति इत्यर्थः शय्योत्थायम् इति उच्चैः कृत्वा इति अस्ति उच्चैः कृत्वा इति उच्चैकृत्य इति तस्य अर्थः अविना कृत्वा इति विनाकृत्य नाना कृत्वा इति नानाकृत्य एकथा भूत्वा इति एकथा भूय इति तूष्णीं भूत्वा इति तूष्णीं भूय इति एतानि उदाहरणानि तस्य उपपदसमासः इत्यस्य भवति अर्थात् एतत् सर्वम् एतदपि बहु दीर्घं प्रकरणमस्ति कानिचन उदाहरणानि तत्र उपलक्षणरूपेण अत्र दत्तानि सन्ति कारणं बहुशः संस्कृते यत्र यत्र दृश्यते बहुशः उपपदसमासः भवति बहुशः सन्ति तर्हि तस्य किञ्चिदेकः भागः अथवा कानिचन उदाहरणानि अत्र दर्शितानि सन्ति एतावदेव तस्मिन् विषये वक्तव्यमस्ति एतावत् किं वदामि उपपदसमासः इति विषयः इदानीम् एतावत्पर्यन्तम् अस्माभिः चर्चितः एतावत् कृत्वा तदा वयम् अग्रे गच्छामः एतावदस्ति एतत् स्लैड् अपरं पश्यामः वयम् इतः पश्यामः अग्रिमः विषयः एवमस्ति बहुव्रीहिसमासः इति तर्हि इदानीं वयं विस्तरेण अध्ययने विस्तरेण वयं पश्यन्तः स्मः इदानीं तत्र तत्पुरुषसमासः सः विषयः इदानीं समाप्तः तत्पुरुषः तदन्तर्गतभेदाः अपि इदानीं समाप्तः विस्तरेण वयं यदा पश्यन्तः अस्म तत्र कर्मधारयः इत्यादि एतत् सर्वम् इदानीं जातं कारणं गतसप्ताहद्वयेन अयं विषयः आरब्धः अस्ति तत्र वयम् आरम्भे समासभेदविस्तरः इति आरभ्य तत्पुरुषसमासस्य पूर्णविवरणं वयम् एतावत्पर्यन्तं कृतवन्तः इदानीं तत्पुरुषसमासोत्तरं बहुव्रीहिसमासः इति अस्ति कारणम् अस्माभिः बहुव्रीहिसमासः तदनन्तरं द्वन्द्वसमासः तदनन्तरम् ईषद्मात्रम् अव्ययीभावसमासः एतावत्पर्यन्तमेव एतस्मिन् चतुर्थप्रकरणे अस्माभिः द्रष्टव्यमस्ति तदनन्तरं पुनः पञ्चमं प्रकरणमिति तत्र किञ्चित् विशिष्टविषयान् तत्र सूचयति षष्ठप्रकरणे प्रक्रियाविषये प्रतिपादयति सप्तमप्रकरणं नाम यदा शब्दानां समासकरणमेव तत्र अभ्यासाः अधिकतया भवन्ति एतावदस्ति एतेन सह अस्माकं विषयः समाप्तः भवति एतावदस्ति तत्र विवरणम् तर्हि तत्र एतस्मिन् प्रकरणे अग्रिमः विषयः बहुव्रीहिसमासः इति अस्ति तत्र समासे बहुव्रीहिः सामान्यतः वयं विषयं जानीमः अन्यस्य पदस्य अर्थे वर्तमानम् अनेकं सुबन्धं समस्यते इति तस्य सूत्रस्य अर्थः अनेकम् अन्यपदार्थे इति सूत्रमस्ति तद् वयं जानीमः अनेकम् अन्यपदार्थे इति एकमेव सूत्रं तत्र
बहुव्रीहि समासे अनेकम् अन्यपदार्थे अन्यस्य पदस्य अर्थे वर्तमानम् अनेकं सुबन्धं समस्यते लिङ्गत्रयेपि बहुव्रीहिः सम्भवति लिङ्गत्रयेपि बहुव्रीहिः भवति इत्यर्थः वयं जानीमः तत्र पदद्वयं भवति अनन्तरं समासः यदा भवति पदद्वयोः अपि अर्थः गौणः भवति ततः अपरः अर्थः भवति यदा उदाहरणाय पीताम्बरः पीताम्बरः कृष्णः पीताम्बरः पीतम् इत्यस्य वर्णविशेषः अम्बरम् इत्युक्ते वस्त्रम् इति अस्ति परन्तु यदा वयं समासं कुर्मः समासोत्तरं पीताम्बरः इत्यस्य कृष्णः इत्यर्थः तर्हि अत्र अन्यस्य पदस्य अर्थे वर्तमानम् अनेकं सुबन्धं समस्यते तत्र कृष्णः इत्यर्थे समस्यते तत्र समासोत्तरं कृष्णः इति अर्थः भवति तत्र यौ द्वौ शब्दौ तत्र स्तः अथवा ये पदे तत्र स्तः तस्य अर्थः तु मुख्यः न भवति तस्य अर्थः गौणः भवति इत्यर्थः इति तस्य आशयः अनन्तरं सामान्यतः बहुव्रीहि समासः गौणः भवति उपसर्जनमस्ति उपसर्जनम् इत्युच्यते तेन कारणेन यद् विशेष्यं भवति तद् विशेषानुगुणं तस्य लिङ्गं भवति यदा यदि विशेषं पुल्लिङ्गे भवति समस्तमासः अपि पुल्लिङ्गे भवति विशेष्यं नपुंसकलिङ्गे भवति समासे अपि नपुंसकलिङ्गे यदि विशेषं स्त्रीलिङ्गे भवति समासः अपि स्त्रीलिङ्गे भवति तस्मादेव तन्मनसि निधाय आचार्यः अत्र आचार्येण उच्यते लिङ्गत्रयेपि बहुव्रीहिः सम्भवति इति लिङ्गत्रयेपि बहुव्रीहिः सम्भवति इति तदेव मनसि निधाय आचार्यः उक्तम् तत्रापि भिन्नभिन्नप्रकारस्य बहुव्रीहिसमासः भवति तत्र एकमस्ति सामान्य बहुव्रीहि इति एकमस्ति अथवा समानाधिकरण बहुव्रीहि इति उच्यते एकः विशेषः सामान्य बहुव्रीहिः द्वितीयमस्ति व्यधिकरण बहुव्रीहि इति द्वितीयः विषयः तृतीयः विषयः अस्ति संख्योत्तरपदः इति एकमस्ति पुनः संख्या उभयपदः इति एकमस्ति सह पूर्वपदः इति अस्ति व्यतिहारलक्षणः इति अस्ति दिगन्तराळलक्षणः इति अस्ति नै बहुव्रीहिः अस्ति प्रातिबहुव्रीहिः अस्ति उपमानपूर्वपदः बहुव्रीहिः अस्ति किञ्चित् ईषन्मात्रं तत्पुरुषस्य इव अत्रापि अस्ति तर्हि आहत्य एतावन्ति दश भेदाः अत्र चर्च्यन्ते दश भेदानाम् उदाहरणानि अत्र चर्चितानि सन्ति इत्यर्थः तत्र एकैकं वयं पश्यामः तत्र प्रथमं किमस्ति सामान्य बहुव्रीहिः इति उच्यते सामान्य बहुव्रीहिः इत्युक्ते तस्य अपरं नाम समानाधिकरण बहुव्रीहिः इति अस्ति समानाधिकरण बहुव्रीहिः इति सामान्य बहुव्रीहिः नाम समानाधिकरण बहुव्रीहिः इति एतस्य वैशिष्ट्यं किमस्ति इति वयं पश्यामः तत्र पश्यतु बहुव्रीहिः सामान्यः विशेषश्चेति द्विधा इति पूर्वम् उक्तम् एतद् इदानीं प्रथमवारं वदामि इति न इतः पूर्वमपि एषः विषयः चर्चितः अस्ति बहुव्रीहिः सामान्यः विशेषश्चेति द्विधा इति पूर्वम् उक्तम् तत्र किमस्ति समानाधिकरण बहुव्रीहेरेव अत्र सामान्यशब्देन व्यवहृतः इति उक्तम् समानाधिकरण बहुव्रीहिरेव अत्र सामान्यशब्देन व्यवहृतः तत्र एवमस्ति समानाधिकरणं नाम किमस्ति अत्र अधिकरणमिति विभक्ति अत्र एकस्मिन् समासे यानि पदानि भवन्ति तानि पदानि समानविभक्तिकानि भवन्ति सामान्यतः समासे यानि पदानि भवन्ति तानि पदानि विग्रहवाक्ये
विग्रहवाक्ये समानविभक्तिकानि भवन्ति तदेव समानाधिकरणम् इति उच्यते समानाधिकरणम् इति उच्यते तर्हि समानाधिकरणं भवति अत्र तादृश समासः समानाधिकरण बहुव्रीहि इति उच्यते उदाहरणैः वयं द्रष्टुं शक्नुमः तत्रापि एवमस्ति किं सामान्यः षोडा इत्युक्तम् अर्थात् सामान्य बहुव्रीहिः षट् प्रकाराणां भवति षट् प्रकारस्य भवति तेषां षण्णामपि पृथक् पृथक् उदाहरणानि अत्र न उल्लिख्यन्ते षट्सु भेदेषु कुत्र अन्तर्भवति षट्सु भेदेषु कुत्र अन्तर्भवति इति स्वयं ऊह्यम् इति तत्र सप्त षड् इत्युक्ते तत्र एवमस्ति भिन्न भिन्न विभक्तिम् आश्रित्य तत्र एकैकम् उदाहरणं तत्र प्रतिपादयति तत्र आहत्य षड् भेदाः भवन्ति तस्मात् वयं पश्यामः तत्र कुत्र एतद् भवति इति तत्र षष्ठी विभक्तिं विहाय अन्यासु विभक्तिषु भवन्ति षष्ठी विभक्ति तु न तत्र तादृश शब्दाः न षष्ठी विभक्ति अस्ति न एतद् नास्ति तत्र प्रथमा विभक्ति न भवति तद् विहाय अन्य सर्वं तत्र भवति तद् एकैकम् उदाहरणेन वयम् एकैकेन उदाहरणेन यदा पश्यतु तत्र प्रथमम् अस्ति एतद् पश्यतु ऊठः रथः येन इति ऊठरथः इति अस्ति एतद् वस्तुतः अश्वः वा भवतु अथवा वृषभः वा भवतु एतस्य विशेषणमस्ति ऊठः रथः येन इति अस्ति तत्र पश्यतु अत्र एतस्य वैशिष्ट्यं नाम समानाधिकरणमस्ति तत्र समान ऊठः रथः इति समानमस्ति समानविभक्ति अस्ति ऊठरथः इत्यत्र ऊठः रथः इत्यत्र समान अधिकरणम् इत्युक्ते समानविभक्ति येन सह इति तर्हि अत्र येन इति तृतीया अस्ति तर्हि अयं समासः एतादृशः भवति तृतीयार्थबहुव्रीहिः भवति एषः समासः तृतीयार्थबहुव्रीहिः कारणम् अत्र एतस्य अर्थः तृतीयार्थः अस्ति ऊठः रथः येन कः सः अश्वः अथवा वृषभः यत्किमपि तत्र भवितुम् अर्हति तस्य विशेषम् ऊठरथः इति गौणः प्रयोगः उपसर्जनम् अस्ति कस्यचित् विशेषणम् अस्ति ऊठरथः इति तत् कस्यस्य एकं तु अश्वः भवितुम् अर्हति अन्यथा वृषभः भवितुम् अर्हति एवम् अस्माभिः तत् द्रष्टव्यं भवति तर्हि ऊठः रथः येन सह इति ऊठरथः अपरं पश्यामः आरूढं यानं येन सह अत्र द्वितीया अस्ति आरूढं यानं येन सह इति आरूढयानः आरूढयानः राजा आरूढयानः सेनानी इति किमपि भवितुमर्हति यदा यानम् आरूढः कोऽपि वा भवितुमर्हति पुल्लिङ्गशब्दः तत्रापि तृतीयार्थबहुव्रीहिः अस्ति आरूढं यानं येन सह इति आरूढयानः तृतीयार्थबहुव्रीहिः अस्ति एतदपि तृतीयार्थबहुव्रीहिः अस्ति यदा कृतं भोजनं येन सह इति कृतभोजनः इति सः कृतभोजनः अस्ति इत्युक्ते सः भोजनं कृतवान् अस्ति इत्यर्थः कृतं भोजनं येन सह कृतभोजनः महोदय अत्रापि कृतं भोजनम् इति द्वितीया विभक्ति वा हा अस्तु कृतं भोजनं येन इति कृतभोजनः न तत्र पश्यतु येन भोजनं कृतम् इति अस्ति तत्र सः इत्यर्थः सो किं विभक्ति किमस्ति आरूढं यानम् इति द्वितीया विभक्ति ऊढः रथः प्रथमा विभक्ति तो अतः कृतं भोजनं येन द्वितीया विभक्ति द्वितीया अस्तु या अहम्
इति चिन्तयामि। प्रविष्टा शाला येन सह, प्रविष्टा शाला येन सह इति पुल्लिङ्गशब्दः प्रविष्टशालः, प्रविष्टशालः इति प्रयोगः। पुनः अपरम् एकमस्ति तत्र अधीतं काव्यं यया, अत्र स्त्रीलिङ्गशब्दः अधीतं यया काव्यम् क्षम्यताम्, अत्र कर्मणि प्रयोगः भवति, प्रथमा विभक्तिरेव भवति, तत्र प्रथमा विभक्ति भवति, यया काव्यम् अधीतं, यया इति अस्ति खलु, तत्र अयं प्रयोगः कर्मणि प्रयोगः। अयं कृतं भोजनम् इत्यत्रापि क्षम्यतां, तत्रापि प्रथमा विभक्तिरेव भवति। किमर्थम् इत्युक्ते तत्र भोजनम् इति कृतम् इति कर्मणि प्रयोगः, कृतम् इति कर्मणि प्रयोगः इति कृत्वा तत्र तस्य कर्म भोजनं तत् प्रथमा विभक्तौ एव भवति। क्षम्यतां, मम किञ्चित् अनवधानेन अहं इति उक्तवान्, अनवधानेन उक्तवान्, अवगतं महोदय, धन्यवादः। अनवधानेन उक्तवान्, क्षम्यताम्। अधीतं काव्यं यया इत्यत्रापि एवमेव अस्ति, यया अधीतम् इति अस्ति। तत् कृतप्रत्ययः कर्मणि भवति, तेन कारणेन तस्य कर्म प्रथमा विभक्तौ भवति। यया काव्यम् अधीतम् इति प्रथमा। अधीतकाव्या इति प्रयोगः भवति। अधीतकाव्या इति स्त्रीलिङ्गविषयः। अधीतकाव्या महिला, अधीतकाव्या बालिका इति तत्र प्रयोगः भवति। पश्यतु, धृतानि पुष्पाणि यया सा इति अस्ति। धृतानि पुष्पाणि यया सा इति धृतपुष्पा, धृतपुष्पा महिला इति, या कापि पुष्पाणि धृतवती अस्ति इत्यर्थः। तत्रापि एवमेव प्रयोगः, धृतानि पुष्पाणि यया सा इति धृतपुष्पा इति। उद्धृतः ओदनः यस्याः सा इति, यस्याः इति अर्थात् किं भवति, पंचमी, पंचमी अस्ति, अर्थात् काचित् स्थालिका, स्थालिकायां तत्र किं भवति, स्थालिकायां ओदनः आसीत्, तस्मात् ओदनः निष्कासितः। उद्धृतः ओदनः यस्याः सा इति उद्धृत उदना, उद्धृत उदना स्थाली इति। तस्मिन् यथा ओदनं स्वीकृतमिति तथा तस्मिन् अर्थे उद्धृत ओदनः यस्याः सा इति उद्धृत ओदना। स्थाली इत्यस्य विशेषणम् अस्ति, पात्रविशेषणं। पतितानि पर्णानि यस्मात् सः इति, एतदपि समानमस्ति, पञ्चम्यर्थ बहुव्रीहि भवति, पञ्चम्यर्थ बहुव्रीहि भवति। तत्र पतितानि पर्णानि यस्मात् सः पतितपर्णः वृक्षः, पतितपर्णः वृक्षः इति अस्ति। यस्मात् पर्णानि पतितानि भवन्ति इति अर्थे। तत्र गलितानि पुष्पाणि यस्याः सा, गलितपुष्पा लता इत्यर्थः। गलितपुष्पा लता, यथा काचित् लता, तस्मात् पुष्पाणि सर्वाणि पतितानि सन्ति, गलितानि सन्ति। तर्हि सा लता गलितपुष्पा इति उच्यते, गलितपुष्पा इति उच्यते तत्र। अनन्तरं पश्यामः, एतदपि अस्ति षष्ट्यर्थ बहुव्रीहि। चित्राः गावः यस्य सः इति चित्रगुः, एतदपि अस्माभिः पूर्वं दृष्टमस्ति, इदानीं पुनरेकवारं तत्र विवरणमस्ति। चित्राः गावः यस्य सः इति चित्रगुः इति अस्ति। अपरं पश्यतु, रूपवती भार्या यस्य सः रूपवत् भार्यः इति अस्ति। तत्र पश्यतु, रूपवत् भार्यः इत्यत्र मूलतः सः शब्दः रूपवती भार्या इति अस्ति, परन्तु यदा समासः भवति
तर्हि रूपवती इति यत् पूर्वपदमस्ति तस्य पुल्लिङ्गभावः भवति, तस्मादेव रूपवद्भार्यः इति प्रयोगः भवति। तदेव तत्र दर्शितमस्ति, किं पूर्वपदे पुंवद्भावः इति तत्र उक्तमस्ति। तदा एकः नियमः अस्ति, तद् पूर्वमपि अस्माभिः चर्चितमस्ति। पूर्वम् अस्मिन् विषये चर्चा जाता अस्ति इति कृत्वा भवन्तः कदाचित् स्मरेत्। तत्र कर्मधारये समानाधिकरणं बहुव्रीहौ च पूर्वपदं स्त्रीलिङ्गे विद्यमानं सत् भाषितपुंस्कमपि यदि भवति तर्हि पुल्लिङ्गवत् रूपं भवति इति वयं इतः पूर्वमपि अहं यदा विशेषनियमान् उक्तवान् तदा उक्तवान्। यदा उदाहरणाय दीर्घरज्जुः अनन्तरं बहु स्थिता प्रज्ञा यस्य इति, यदा तत्र बहुव्रीहिसमासे स्थिता प्रज्ञा यस्य सः स्थितप्रज्ञः इति उदाहरणम् अस्माभिः दृष्टमासीत्। एवं द्वित्रि उदाहरणानि तस्मिन् सन्दर्भे अहम् उक्तवान् आसम्। किमर्थं, एतादृशसमासः भवति तर्हि तत्र पूर्वपदस्य पुंवद्भावः भवति इति, पूर्वपदे पुंवद्भावः इति तत्र नियमः। रूपवद्भार्यः गंगा भार्या यस्य सः, पश्यतु अत्र तथा न भवति। अत्र गङ्गाभार्यः इति न भवति, गङ्गाभार्यः इति भवति। तस्य नियमः कथम् इत्युक्ते, यः शब्दः पूर्वपदं यद् भवति, यः शब्दः यत् पदं तद् भाषितपुंस्कं भवति चेत् अयं नियमः। भाषितपुंस्कम् इति अहं पूर्वम् उक्तवान्, यस्यैव शब्दस्य त्रिषु लिङ्गेषु प्रयोगः भवति। अर्थात् पुल्लिङ्गेपि मिनिमं, पुल्लिङ्गे स्त्रीलिङ्गे च यस्य प्रयोगः भवति तद् भाषितपुंस्कम् इत्युच्यते। अर्थात् एकः शब्दः तस्य पुल्लिङ्गेपि प्रयोगः भवति, नपुंसकलिङ्गेपि प्रयोगः भवति, स्त्रीलिङ्गेपि प्रयोगः भवति, तद् भाषितपुंस्कम् इत्युच्यते। अत्र भाषितपुंस्कं भवति चेत् पुल्लिङ्गं भवति। यदि यः शब्दः भाषितपुंस्कं नास्ति तर्हि पुल्लिङ्गे न भवति, यथा अस्ति तदेव भवति। यदा पश्यतु रूपवती इति शब्दः, रूपवती इति शब्दस्य वैशिष्ट्यं नाम रूपवान् इत्यपि अस्ति, रूपवत् इत्यपि वक्तुं शक्नुमः वयं नपुंसकलिङ्गे। अर्थात् तत्र त्रिषु लिङ्गेषु अपि तस्य शब्दस्य प्रयोगः रूपवती इत्यस्य। रूपवती अपि अस्ति, रूपवान् अपि अस्ति, मिनिमं लिङ्गद्वये तु अस्ति एव। परन्तु गङ्गा इति शब्दः तथा भाषितपुंस्कः न। गङ्गा इति शब्दस्य स्त्रीलिङ्गे एव प्रयोगः, तस्य पुल्लिङ्गे प्रयोगः नास्ति, नपुंसकलिङ्गेपि प्रयोगः नास्ति। तस्मात् अयं शब्दः भाषितपुंस्कः न। अतः तत्र किं न भवति, तत्र भाषितपुंस्कः न इति कृत्वा अत्र पुंवद्भावः न भवति, अतः न पुंवद्भावः इति अस्ति। तदेव गङ्गा भार्या यस्य सः इति गङ्गाभार्यः इत्येव भवति, गङ्गाभार्यः इति प्रयोगः न भवति। गङ्गाभार्यः शिवः इत्यर्थः, परमेश्वरः। सर्वाप्रिया यस्य सः इति सर्वप्रियः। पश्यतु अत्र भाषितपुंस्कमस्ति, सर्वाप्रिया यस्य सः इति अस्ति। अत्र सर्वा इति शब्दः पुल्लिङ्गेपि भवति, स्त्रीलिङ्गेपि भवति। सर्वः इत्यपि प्रयोगः अस्ति, सर्वा इत्यपि प्रयोगः अस्ति। तस्मात् अयं शब्दः भाषितपुंस्कशब्दः। तस्मात् अत्र पुल्लिङ्गे पुंवद्भावः भवति। सर्वप्रियः इति तस्य स्त्रीप्रत्ययस्य लोपः भवति। सर्वा इति टाप् अस्ति, तत् टाप् प्रत्ययः लुप्यते, तस्मात् सर्वप्रियः इति प्रयोगः भवति। पश्यतु, पाचिका भार्या यस्य सः। इदानीं भवन्तः पृच्छन्ति, अरे पाचिका इति शब्दः भाषितपुंस्कमस्ति खलु, कारणं पाचकः इति पुल्लिङ्गेपि प्रयोगः अस्ति। तर्हि किमर्थम् अत्र पाचिका भार्यः इति, पाचकभार्यः इति किमर्थं नास्ति इति प्रश्नः भवति। तथा न कर्तुं शक्यते, कारणं तत्र एकः नियमः अस्ति। यदा उभधायां ककारः भवति तत्र तादृशप्रयोगेषु तत्र किं न भवति, तस्य
किं भवति भाषितपुंस्कम् अस्ति चेदपि तत्र स्त्रियां न पुंवत् इति अस्ति। तत्र उपधा उपधा इत्युक्ते पाचिका इति शब्दः। पाचिका इति शब्दस्य अन्तिमवर्णः आकारः, ततः पूर्ववर्णः ककारः। उपधा इत्युक्ते अलोन्त्यात् पूर्व उपधा इति नियमः। अलोन्त्यात् पूर्व उपधा इत्युक्ते अन्तिम अल् अन्तिमः वर्णः, तस्मात् पूर्वं यः वर्णः भवति सः तत्स्थानम् उपधा इत्युच्यते। तर्हि पाचिका इत्यत्र अन्तिमः वर्णः आकारः, ततः पूर्ववर्णः ककारः। तर्हि तस्य उपधायां ककारः अस्ति। अयं शब्दः कोपथः इत्युच्यते। कोपथः इत्युक्ते ककारः उपधायाम् अस्ति। तादृशशब्दानां तत्र पुंवद्भावः न भवति इति विशेषनियमः, अपवादनियमः। तस्य सूत्रमस्ति आचार्यस्य, न कोपथायाः इति। न कोपथायाः इत्युक्ते कोपथायाः स्त्रियां न पुंवत् इति भवति। अत्र पुल्लिङ्गभावः न भवति। पश्यतु, तत्र एतत् सर्वं प्रयोगे वयं पश्यामः। अन्यथा पाचकभार्यः इति प्रयोगः भवति। पाचकभार्यः इत्युक्ते किं भवति? तस्य पत्नी नास्ति, पाचकः इति पुल्लिङ्गशब्दः भवति। अनन्तरं पाचकं विवाहं कृतवान् पुरुषः इति भवति। इत्युक्ते तस्य विवाहः पुरुषेण सह विवाहः जातः इत्यर्थः। पाचकभार्यः इति वदति पुंवद्भावः भवति चेत्। तस्मात् प्रयोगे एवं एतत् सर्वं द्रष्टव्यं भवति। सर्वत्र एवम् एकप्रकारकः नियमः न भवति। अयम् अपवादनियमः। पाचिका अस्ति भार्या, तस्य पाचिका भार्या अस्ति, तस्य कश्चन पुरुषः तस्य पत्नी शेफ् स्यात्, पाचिका स्यात्, तर्हि तस्य सादृशः पुरुषः पाचिका भार्यः पुरुषः इत्यर्थः। तत्र विशेषनियमः। अत्र पश्यतु, अत्र चिन्ता नास्ति। अत्र वैयाकरणी भार्या यस्य सः, वैयाकरणभार्यः इत्यर्थः। वैयाकरणी अत्र एवं प्रयोगः। वैयाकरणी अस्ति, कस्यचित् भार्या वैयाकरणी अस्ति, तत्र कोपथत्वं नास्ति, तस्मात् वैयाकरणभार्यः इति। वैयाकरणभार्यः इत्यत्र वैयाकरणी भार्या इत्येव अर्थः स्वीकरणीयः। अत्र पश्यतु, सुकेशी भार्या यस्य सः इति सुकेशी भार्यः, सुकेशी भार्यः इत्यस्ति। तत्र स्वाङ्गादयः ईकारः, तदन्ता स्त्री न पुंवत् इति अस्ति। तत्रापि एवमेव वस्तुतः सुकेशभार्यः इति वक्तव्यं, कारणं सुकेशः इति पुल्लिङ्गेपि प्रयोगः भवति, सुकेशी इति स्त्रीलिङ्गेपि प्रयोगः भवति। तर्हि किमर्थं सुकेशभार्या इति नास्ति? तर्हि अङ्गवाचकः शब्दः भवति। यदा केशः शरीरस्य एकः अङ्गः, अवयवः, यत्र अङ्गवाचकशब्दाः भवन्ति तादृशसन्दर्भे स्वाङ्गादयः ईकारः, अत्र केश इति अङ्गवाचकशब्दः, तस्मात् यः ईकारः भवति केशी इति ईकारः भवति, तदन्तात् स्त्री न पुंवत्। तत्रापि एकः विशेषनियमः, तत्रापि पुल्लिङ्गं न भवति। स्वाङ्गाच्चेतः इति एकं सूत्रं, तत्सूत्रं तत्र उल्लिखितमस्ति। स्वाङ्गाच्चेतः इति स्वाङ्गादयः ईकारः, तदन्तात् स्त्री न पुंवत् इति तत्र नियमः। तत्रापि एवं विशेषः अस्ति। तत्र एवम् एतावत् अस्ति। तर्हि सुकेशी भार्या यस्य सः इति सुकेशी भार्या इति षष्ट्यर्थबहुव्रीः। अपरः अस्ति, पश्यतु, तत्र कानिचन उदाहरणानि। पट्वी भार्या यस्य सः इति, पट्वी भार्या यस्य सः भाषितपुंस्कमस्ति, तत्र विशेषनियमः नास्ति, तस्मात् पटुभार्यः इति पुंवद्भावः। पट्वी इति निपुणा इत्यर्थः। पटु इति निपुणः, तस्य स्त्रीलिङ्गे पट्वी, अर्थात् यस्य भार्या निपुणा अस्ति
सः पटुभार्यः पट्वी भार्या यस्य सः इति पटुभार्यः इति प्रयोगः। अपरः प्रयोगः दृढा भक्तिः यस्य सः। दृढा भक्ति अत्र न पुंवद्भावः, अत्रापि पुंवद्भावः न भवति। कारणं तत्र एवमस्ति, दृढभक्तिः इति तु सामान्ये नपुंसकम् आश्रित्य तत्र दृढं भक्तिः यस्य सः इति व्युत्पाद्यः। दृढभक्तिः इति अस्ति प्रयोगः, परन्तु तस्य व्युत्पत्ति किञ्चित् भिन्नप्रकारेण भवति। तत्र सामान्ये नपुंसकम् इति सामान्यवाचकानां कृते यदा दृढ इत्यादि सामान्यविषयः, तस्मात् तत्र नपुंसकम् आश्रित्य दृढं भक्तिः इति व्युत्पाद्यं भवति। परन्तु सामान्यतः एवमस्ति, दृढा भक्तिः यस्य सः, दृढा भक्तिः इत्येव प्रयोगः भवति। यदि दृढभक्तिः इति भवन्तः वदन्ति तर्हि तस्य विग्रहवाक्यं भिन्नं भवति, तस्य एतद् विग्रहवाक्यं न भवति इत्यर्थः। विशालाय अक्षिणी यस्य सः, विशालाक्षः, विशालाक्षः इति प्रयोगः। विशाले अक्षिणी यस्य सः, षष्ट्यर्थः भूमिः। यदा निर्गतः वृत्तेः इति, निर्गतः वृत्तेः इति, निवृत्तिः इति वयं वदामः निवृत्ति, रिटैर्मेंट इति वदति खलु, निवृत्ति। कथं तस्य विग्रहवाक्यं, निर्गतः वृत्तेः, अर्थात् निवृत्तिः धर्मः यस्य सः इति अपरं, निवृत्ति धर्मा इति अस्ति, तद् भिन्नार्थे अस्ति। निवृत्तिः धर्मः यस्य सः, षष्ट्यर्थः। वीराः पुरुषाः यस्मिन् सः, वीरपुरुषः ग्रामः, यस्मिन् ग्रामे बहवः वीराः पुरुषाः सन्ति, तर्हि तादृशः ग्रामः वीरपुरुषः ग्रामः इति तस्य अर्थः भवति, एवं तस्य विशेषणं भवति। तत्र एतत्तु सप्तम्यर्थबहुव्रीहिः अस्ति, सप्तम्यर्थे अस्ति अयं प्रयोगः। तर्हि एवं तत्र तृतीयार्थः दृष्टः अस्माभिः, चतुर्थ्यर्थः दृष्टः, पंचमी षष्ठी सप्तमी इति एतानि उदाहरणानि अस्माभिः दृष्टानि सन्ति। तत्र अत्र सामान्यतः सर्वत्र समानार्थः भवति, समान विभक्ति भवति। इदानीं दृष्ट उदाहरणेषु ऊढः रथः, कृतं भोजनम्, अधीतं काव्यं, धृतानि पुष्पाणि, उद्धृतः ओदनः, सर्वत्र समान विभक्ति भवति, समानाधिकरणं भवति। तस्मादेव अयं समासः समानाधिकरणबहुव्रीहिः इति उच्यते इति तस्य नियमः। सामान्य बहुव्रीहिः इति विषयः अत्र एतावत्पर्यन्तम् अस्ति। इतोपि अग्रे व्यतिकरण बहुव्रीहिः इति अस्ति। व्यतिकरण बहुव्रीहेः वैशिष्ट्यं नाम तत्र किमस्ति, तत्र पदद्वयं भवति, पदद्वयं समस्तपदयोः पदेषु यत् पदविग्रहवाक्ये पदद्वयं भवति, तस्य विभक्ति भिन्ना भवति। समान विभक्त्यन्तयोः समासे समानाधिकरण बहुव्रीहिः इत्युच्यते। वयं पूर्वं दृष्टवन्तः, समान विभक्त्यन्तयोः समासे समान बहुव्रीहिः इति उच्यते। विभिन्न विभक्त्यन्तयोः समासे व्यतिकरण बहुव्रीहिः इति कथ्यते। अत्र किं भवति, पदयोर्मध्ये किं भवति, विभक्तिः समाना न भवति, भिन्ना भिन्ना विभक्ति भवति। तर्हि तादृशः बहुव्रीहि समासः व्यतिकरण बहुव्रीहिः इति प्रसिद्धम्। उदाहरणं तत्र पश्यतु, गदा पाणौ यस्य सः इति अस्ति। गदा पाणौ यस्य सः इति गदापाणिः, गदापाणिः भीमः। गदा इति अस्ति प्रथमान्तशब्दः, पाणौ इति सप्तमी। पश्यतु, गदा इति प्रथमान्तशब्दः,
पाणौ इति सप्तमी अत्र व्यधिकरणत्वम् अस्ति समानविभक्ति नास्ति गदा इति प्रथमा विभक्ति पाणौ इति सप्तमी विभक्ति यस्य सः इति षष्ठ्यर्थ बहुव्रीहि गदापाणि इति तस्मात् अयं समासः कीदृशः व्यधिकरण बहुव्रीहि इति उच्यते अत्र पश्यतु गडुः कंठे यस्य सः गडुः नाम ग्रीवादिगतः दुर्मांसगोलः यदा थायराइड इत्यादिकं भवति गले किञ्चित् गडुः इति दुर्मांसगोलः भवति गोलाकारः भवति कंठे तर्हि तादृशः गडुः कंठे यस्य सः इति गडुकण्ठः गडुः नाम ग्रीवादिगतः दुर्मांसगोलः इत्युक्तम् अत्रापि एवमेव अस्ति गडुः इति प्रथमा कंठे इति सप्तमी भाले चंद्रः यस्य सः भालचंद्रः इति प्रयोगः भाले चंद्रः भालचंद्रः शिवः चंद्रः मौलौ यस्य सः इति चंद्रमौलिः शिवः चंद्रः मौलौ यस्य सः इति चंद्रमौलिः इति अस्ति चंद्रमौलिः इति प्रयोगः भवति अत्रापि एवमेवम् अत्रापि विषयः समानमस्ति चंद्रः इति प्रथमा एकवचनम् अनन्तरं मौलौ इति सप्तमी एकवचनं तर्हि विभक्ति भेदः अत्रापि अस्ति तस्मात् चंद्रमौलिः इति व्यतिकरणसमासः विषं कंठे यस्य सः विषकण्ठः विषं कंठे यस्य सः विषकण्ठः शिवः शंकरः अत्रापि समानम् कंठे कालः इति प्रयोगः अस्ति अलुक् समासः इत्युच्यते अत्र किमस्ति अन्यत्र सर्वत्र विभक्ति यद् भवति तत्र विभक्तिलोपः भवति यदा पश्यतु गदा पाणौ तत्र पाणौ इति यत् सप्तमी विभक्ति अस्ति तस्य लोपः जातः गदापाणिः गडुः कंठे इत्यत्र कंठे इति सप्तमी विभक्तेः तत्र लोपः भवति गडुकण्ठः लुक् लोपः भवति भाले चंद्रः भालचंद्रः चंद्रः मौलौ चंद्रमौली विषं कंठे विषकण्ठः परन्तु अत्र अलुक् समासः इत्युच्यते अत्र कंठकालः इति प्रयोगः न भवति कंठे कालः इत्येव प्रयोगः भवति तद्विशेष नियमः कंठे कालः यस्य सः इति कंठकालः अलुक् समासः अयं तस्मादेव अत्र कंठे इत्यस्य सप्तमी एकवचनस्य तत्र लोपः न भवति तत्र कंठे कालः इत्येव भवति कंठकालः इति प्रयोगः न भवति अस्य कारणम् अयं समासः अलुक् समासः इति उच्यते तर्हि एतत् इदानीं व्यतिकरणबहुव्रीहि इति पर्यन्तम् अभवत् अग्रे संख्योत्तरपदम् इति अस्ति संख्योत्तरपदस्य वयम् अग्रिमे वर्गे वयम् अग्रिमशनिवासरे वयं पश्यामः तत् तेन इदानीं वयम् अत्र तिष्ठामः यदा कोऽपि शान्तिमन्त्रस्य उच्चारणं करोति तदनन्तरं समापयामः अहं वदामि किं श्रूयते वा ध्वनिः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् शान्तिः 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 श्री गुरुभ्यो नमः श्री कृष्णार्पणमस्तु।